व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिगरुचिरे पुण्डरीके निषण्णः अम्लानक्षीरमृतवृषदैरंशुभत्प्लावयन्माम् आविर्भूयाद्नरघमहिमा मानसे वागधीशः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति पटले संबद्धाः समेपि विद्वांसः समेपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकः डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। माहेश्वरसूत्राणाम् उपरि यद् भाष्यं वर्तते तस्य व्याख्यानं संजातम्। एतेषां सूत्राणाम् उपरि आचार्येण नंदिकेश्वरेण एका व्याख्या काशिका नाम्नी विहिता। एतेषां सूत्राणां ते तात्विकं व्याख्यानं कृतवन्तः। तद् व्याख्यानं प्रायः अध्ययनाध्यापन परंपरायां तु न विद्यते। प्रायः जनाः तद् व्याख्यानं पठन्त्यपि नहीं। कदाचित् ये अतीव जिज्ञासवः ते अवश्यमेव ग्रन्थमिमं पठन्ति। सर्वेषां कृते बोधनाय नंदिकेश्वरकृतकाशिकायाः यद् व्याख्यानं 14 सूत्रेषु वर्तते तस्यापि ज्ञानं भवत्सु स्यात् इति कृत्वा तद् व्याख्यानम् अयं जनः विदधाति। एतस्य तत्र नंदिकेश्वरकाशिका याश्च कारिकारूपेण वर्तते यत्र 27 कारिकाः सन्ति एतस्मिन् काशिकाग्रन्थे। एतस्यापि व्याख्यानं वर्तते। तत्र एके आचार्याः सन्ति उपमन्युनामधेयाः। ते एतासु कारिकासु भाष्यं कृतवन्तः सन्ति। तत्सर्वं वदामि यथाकालम्। तत्र उपमन्यु इत्यस्य यत् मंगलाचरणं सामान्यरूपेण विहितं तत् पठामि पूर्वं। नमः शिवाय देवाय सर्वज्ञाय परात्मने यस्योन्मेषनिमेषाभ्यां व्यक्ताव्यक्तमिदं जगत् गुरुं शिवं कुमारं च शिवतत्त्वविशारदं प्रणम्य नन्दिकेशादीन् शिवभक्तान् मुहुर्मुहुः काशिकामादि सूत्राणां नंदिकेशकृतां शुभां लोकोपकारिणीं दिव्यां व्याकरोमि यथामति। उपमन्युः महामहोपाध्याय शिवकुमारस्य शिष्यः इति अनेन मंगलाचरणेन प्रतीयते। अतएव मंगलाचरणे सः कथयति पूर्वं भगवन्तं शिवं नत्वा तत्र सर्वज्ञाय परमात्मने शिवाय नमस्कृत्य तादृशं यत् स्वरूपं वर्तते भगवतः शिवस्य यस्य उन्मेष निमेषाभ्याम् इदं
व्यक्ताव्यक्त जगत संजायते एवं रूपेण तत्र प्रतिपादितं। शिवतत्व विशारदं गुरुं शिवं कुमारं नत्वा एवं रूपेण सस्तौति। प्रणम्य नंदिकेशादीन शिवभक्तान् मुहुर्मुहुः। नंदिकेशादि शिवभक्तानां तत्र प्रणामं विदधाति। अनेन ज्ञायते यत् अयं नंदिकेशः साक्षात् नंदिकेश्वरः एव इति वक्तुं शक्यते। काशिकाम् आदिसूत्राणां नंदिकेशकृतां शुभां लोकोपकारिणीं दिव्यां व्याकरोमि यथामति। तो आदिसूत्राणां नंदिकेशकृतां शुभां काशिकां लोकोपकारिणीं दिव्यां यथामति व्याकरोमि। तो आदिसूत्राणां चतुर्दशसूत्राणां शुभां लोकोपकारिणीं दिव्यां नंदिकेशकृतां काशिकां या शोभना लोपकारिणी अर्थात यया काशिकया चतुर्दशसूत्राणां यत् तात्विकं स्वरूपं तद्ज्ञातं भवतु इति कृत्वा तत्र लोकोपकारिणीत्वं दिव्यात्वं तस्याः काशिकायाः विद्यते। इदं पद्यं प्रायः सर्वत्र पठ्यते। नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तु कामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजानम्। अत्र नटराजराजः सनकादिसिद्धान् उद्धर्तु कामः नृत्तावसाने नवपञ्चवारं ढक्कां ननाद शिवसूत्रजालं विमर्शे इति एतस्य कारिकायाः अन्वयः। नटराजराजः इति भगवतः शिवस्य विशेषणं वर्तते। सः शिवः सनकादिसिद्धान् उद्धर्तु कामः। तो सनकादिसिद्धानाम् उद्धारः कथं स्यात्? यतो हि तेषां तत्र विशेषणं वर्तते सिद्धत्वं। सनकादिसिद्धाः सनकादिसिद्धाः एतस्य तात्पर्यं वर्तते सनक सनंदन सनत्कुमाराः एते चत्वारः सन्ति। नंदिकेशः पतंजलिः व्याघ्रपाद वसिष्ठादि एतेषां सर्वेषाम् उद्धर्तु कामः। एवं रूपेण तेषाम् उद्धारः किं? केवलम् एतेषां चतुर्दशसूत्राणां केवलं तत्र उपदेशेनैव सम्भवं किं वा? यतो हि एतैः सूत्रैः केवलं व्याकरणशास्त्रस्य ज्ञानं भवति एतत्सूत्रद्वारा। तत् एतत्सूत्रद्वारा प्राप्ताः ये प्रत्याहाराः तैः प्रत्याहारैः विहितं यद् व्याकरणशास्त्रं तेन तस्य ज्ञानं भवति। व्याकरणज्ञानेन केवलं शब्दज्ञानं अथवा शब्दस्वरूपस्य ज्ञानं स्फोटात्मकस्य शब्दब्रह्मणः ज्ञानम् इति तद् वक्तुं शक्यते। किन्तु यत् अध्यात्मस्वरूपं वर्तते तस्य ज्ञानं कथं स्यात्? यतो हि ऋते ज्ञानान्न मुक्तिः इति रीत्या यावत् ब्रह्मज्ञानस्य तत्र सम्यक् स्वरूपं न प्राप्नुयात् तावत् उद्धारः कस्यापि सम्भवः नास्ति। ब्रह्मज्ञानेन किं भवति? ब्रह्मज्ञानेन तावत् शरीरात्मवादस्य निवृत्तिः, परब्रह्मणि तत्र भक्तिः, भक्त्यनन्तरं भक्तिः पराकाष्ठा यदा भवति तदा प्रवृत्तिः शरणागतिः, तयैव पुनः तत्र परब्रह्मसान्निध्यं प्राप्य मोक्षः प्राप्यते। अन्यत्र तत्र जीवन्मुक्तस्वरूपमपि भवति। यदा ब्रह्मणः तत्र स्वकीयस्य पृथक् भावस्य अननुभवात् तत्रैव एकात्मत्वं तिष्ठति। अतएव अहं ब्रह्म इत्यकारकमपि ज्ञानं भवति कस्यचिन्मते।
तत्रापि जगत् मिथ्या ब्रह्म सत् इत्येवं रूपेण ज्ञानस्य ज्ञानं भवति, तदैव मुक्तिः भवति इत्यपि एकः प्रकल्पः। एवं रूपेण तत्र ज्ञानादेव मुक्तिः, कृते ज्ञानान्न मुक्तिः इत्यस्य तात्पर्यम् आगच्छति। तो केवलं महेश्वरसूत्रप्रवचनेन कथं तत्र तादृशम् अध्यात्मज्ञानं भवेत्, यतोहि तत्र केवलं वर्णज्ञानं भवति आयुण् रेल् इत्यादिभिः, तर्हि कथं सनकादिसिद्धानाम् उद्धारः भवितुमर्हेत् इति काचन शंका प्रजायते। सनकादिसिद्धान् उद्धर्तुं कामः नवपञ्चवारं ढक्कां डमरुकां न नाद, तो तेन नादेन ते सनकादिसिद्धाः अयु प्रभृति शब्दान् तत्र श्रुतवन्तः, एवमेव पाणिनिः अपि श्रुतवान्। अतएव एतेषां समेषां गणना अत्र वर्तते। तानि सूत्राणि तत्र पाणिनिप्रभृतयः ये आचार्याः ते गृहीतवन्तः तदुपदेशेन एवं रूपेण एतस्य विचारः वर्तते। अत्र नृत्तावसाने नटराजराजः इत्यत्र एतस्य मङ्गलत्वमपि भवति, यतोहि भगवतः शिवस्य यत् नृत्यम् अत्र वर्तते, नृत्य इत्यत्र कश्चन भेदोऽपि दर्शितः वर्तते। अत्र भगवतः शिवस्य यन्नृत्यं ताण्डवाख्यं तत्र समयद्वये भवति स्म। यदा भगवन्तः शिवाः अतीव प्रसन्नाः भवन्ति तदा तेषाम् एतत् नृत्यं भवति, यदा ते अतीव क्रुद्धाः भवन्ति तदैव नृत्यं भवति, यदा सृष्टिप्रलयकालः तस्मिन् समयेपि तेषां नृत्यं भवति, यदा ते प्रसन्नाः भवन्ति तदापि नृत्यं भवति। अतएव अत्र प्रसन्नावस्थायामेव नृत्तावसाने नटराजराजः इति उक्तं वर्तते। अतः अत्र मङ्गलाचरणत्वम् एतस्य जायते। तो विश्वरूपविलासवैचित्र्यचमत्कार प्रवीणत्वात् अयं नटराजराजः, यतोहि विश्वरूपविलासवैचित्र्यचमत्काराः ये भवन्ति तेषां समेषां चमत्काराणाम् अयं ज्ञातः वर्तते, अतः तत्र प्रवीणः भवति। अतएव नटराजराजः ताण्डवाख्यो रासमात्रविलासवैचित्र्यचमत्कार प्रवीणत्वस्य तु अन्यत्र नटादौ सत्त्वात् तेषां तादृशं स्वरूपं न वर्तते। अतएव अत्र एतेषां तत्र नटराजराजत्वं वर्तते। अतएव एतस्य काशिकाग्रन्थस्य मङ्गलाचरणम् अनेन जायते। अत्र एतत् शिवसूत्रजालम् अर्थात तत्र कथं तत्र नादेन तत्र अयुण् एवं रूपाणां शब्दानां स्वरूपं कथं प्रकटयति स्म इत्यपि प्रायः जिज्ञासा भवति समेषां हृदि। कारणमित्थमस्ति यत् केवलं तत्र नादेन समेषामपि नादानां तत्र कश्चन एकः अनुकरणात्मकः शब्दः भवति। यथा तत्र मृदङ्गादयः तत्र धिक् धाक् एवं रूपेण तेषां कृते केचन शब्दाः विहिताः वर्तन्ते, अन्येषां सारेगामापाधाने इत्येवं भूताः शब्दाः तत्र वर्तन्ते। तत्र ढक्कानादिविषयेपि तत्र धाधिन् प्रभृतयः शब्दाः स्युः, किन्तु अत्र ढक्कानिनादेन चतुर्दशवादनेन तत्र एतेषां चतुर्दशसूत्राणां यत् समुत्पत्तिर्जाता तत् कथम् इति न तत्र सम्यक्तया ज्ञातुं शक्यते। एतस्मिन् विषये अत्र उपन्युः
प्रतिपादयति वितत निनादोद्भूत वर्णात्मकम आद्यम अतिरहस्यम एतत् शिवसूत्र जालम। अर्थात तत्र यत् नाद विस्तारः भवति तो तत्र एते वर्णाः तेन नादेन तेन रूपेण तत्र ते वर्णाः तत्र उद्भूताः तेनैव रूपेण। यदा इत्थम् उच्यते धाधिन्तिक् इत्येवं रूपेण तेषां यत् स्वरूपं वर्तते तत् कथम् अयुणित रूपेण अभवत्। एतदेव वैचित्र्यं भगवतः शिवस्य। ते किमपि कर्तुम् अकर्तुम् अन्यथा कर्तुं समर्थाः सन्ति। तेषां निनादेन येषां वर्णानां तत्र प्रतीतिः भवति त एव वर्णाः अयुणप्रभृतयः सन्ति। अतएव तत्र अनुबन्धसहितानि एतानि सूत्राणि ननादेन दर्शितानि। एतत्सर्वं व्याख्याकारैः तत्र व्याख्यातं यत् अनुबन्धाः तु महेश्वरकृता एव। अनेन रूपेण तेषाम् अनुबन्धानामपि स्थितिः उपदेशसमये एव आसीत् इति वक्तुं शक्यते। अतएव तेषां चतुर्दशरूपत्वं भवति। सूत्रत्वव्यवहारः यत् वर्तते तत् चतुर्दश अनुबन्धान् आदाय वर्तते। एतत् सूच्यते नवपञ्चवारं ढक्कां निनाद इत्यनेन। अतएव तत्र अनुबन्धः तु महेश्वरकृता एव इति व्याख्याकारः व्याख्यायन्ते। तत्र तेषाम् अद्भुतः यः ढक्का निनादः सञ्जातः तेन तेषां वर्णस्वरूपाणाम् एव स्थितिः सञ्जाता। तेषां ग्रहणं कृतवन्तः तत्र पाणिनिप्रभृतयः आचार्याः। तेषां तत्र व्याख्यानम् अत्र भवति विमर्शयोरूपेण। अत्रैव द्वितीया कारिका वर्तते। अत्र सर्वत्र सूत्रेषु अन्त्यवर्णचतुर्दशं धात्वर्थं समुपादिष्टं पाणिन्यादिष्टसिद्धये। एषापि कारिका प्रायः सर्वत्र प्रसिद्धा वर्तते। जनाः एतद्विषये जानन्ति एव। तो अत्र सूत्रेषु नाम चतुर्दशसूत्रेषु सर्वत्र अर्थात् समेषु सूत्रेषु अन्त्यवर्णचतुर्दशम्। तो अन्त्याः वर्णाः येषु के अन्त्यवर्णाः चतुर्दशसङ्ख्याः येषु तत् अन्त्यवर्णचतुर्दशम् समूहः भवति। अर्थात् तत्र अनुबन्धरूप ये वर्णाः चतुर्दशसङ्ख्यात्मकाः येषु सूत्रेषु सन्ति तत्सूत्रसमुदायः अन्त्यवर्णचतुर्दशम् भवति। अर्थात् येषु चतुर्दशेषु सूत्रेषु अन्त्याः वर्णाः तत्र अनुबन्धाः सन्ति एवं रूपेण अनेन सूच्यते। अत्र सर्वत्र सूत्रेषु अन्त्यवर्णचतुर्दशम्। तत् अन्त्यवर्णचतुर्दशं किमर्थं विहितं वर्तते तस्य विषये उक्तम् अस्ति। धात्वर्थम् अनेन किं ज्ञायते? धात्वर्थम् इत्यस्य स्वरूपं भवति धातुमूलकशब्दशास्त्रप्रवृत्त्यर्थम्। यतो हि सर्वं नाम धातुजमः।
इत्यपि एकः सिद्धान्तः। सर्वाणि प्रातिपदिकानि धातुजानि। अत्र प्रतिपादनं कस्य भवति? यतो हि अस्माकं वैयाकरणसिद्धान्ते वाक्यमेव मुख्यं वर्तते। वाक्यस्फोटेति निष्कर्षे, निष्कर्षे वाक्यस्फोटः एव मुख्यः इति मतस्थितिः एवं रूपेण तत्र दीक्षितः भवति। तत्र एवमेव तत्र ये आचार्याः सन्ति ते तथैव वदन्ति। वाक्यस्फोटोति निष्कर्षे तिष्ठति मतिस्थितिः साधु शब्देन्तर्गता ही बोधका न तत्स्मृता एवं रूपेण तत्र वैयाकरण भूषणकारिकायां लिखितं वर्तते। अतएव अत्र धात्वर्थं धातुजानि सर्वाणि प्रातिपदिकानि क्रियापदानि धातुजानि सन्त्येव। एतत्सम्पूर्णस्य वाक्यस्य मूलत्वेन धातवः सन्ति इति कृत्वा धात्वर्थं सम्पादिष्टम् इत्युक्तं वर्तते। कथम् एतेषां व्याख्यानं भवति? पाणिन्यादिष्टसिद्धये। पाणिन्यादिष्टसिद्धे इत्यस्य किं तात्पर्यम्? यतो हि पाणिन्यादयः ये मुनयः सन्ति तेषां मुख्यमिष्टं किमस्ति? पदसाधुत्वविधानं, पदान्वाख्यानं, पादानाख्यानेन वाक्यान्वाख्यानम् एवं रूपेण तत्र स्वरूपं वर्तते। अदेव सिद्धान्तद्वयं। तत्र वाक्यान्वाख्यानपक्ष, तत्र वाक्यसंस्कारपक्षः, पदसंस्कारपक्षः इति तत्र पक्षद्वयम् आश्रितं वर्तते वैयाकरणनिकाये। अतएव अत्र पाणिन्यादिष्टसिद्धये एतेषां तत्र अन्त्यवर्णचतुर्दशयुक्तं ये तत् यः सूत्रसमुदायः वर्तते तस्य उपदेशः अत्र कृतः वर्तते। अतएव तत्र अन्यत्रापि उक्तं वर्तते अन्त्यवर्णसमुद्भूताः धातवः परिकीर्तिताः। धातवः परिकीर्तिताः, अन्त्यवर्णसमुद्भूताः धातवः परिकीर्तिताः, एतस्य किं तात्पर्यम्? अर्थात् अन्त्यवर्णसंयुक्ताः ये तत्र सूत्रविशेषाः चतुर्दश सन्ति तैः समुद्भूताः धातवः नाम धातुमूलकशब्दशास्त्र विचारः परिकीर्तिताः, विचाराः परिकीर्तिताः, कथिताः, सम्पादिताः। अयमिति सूत्रविषये नंदकेश्वर काशिका तत्र कारिका वर्तते। अकारो ब्रह्मरूपस्य निर्गुणः सर्ववस्तुषु चित्कला मिं समाश्रित्य जगद्रूप उणीश्वर। अर्थात यह अकारः ब्रह्मरूपः परमेश्वरः कथं जगतः रचनां विदधाति, तो किं करोति? सः पूर्वं तत्र मायां प्रकृतिम् आश्रयति, तो चित्कलाम् इम समाश्रित्य सह च अकारः ब्रह्मरूपः कीदृशः सर्ववस्तुषु निर्गुणः। तत्र सर्वेषां तत्र सर्ववस्तुषु निर्गुणः वर्तते। स कस्मिंश्चित् वस्तुषु तत्र तस्य तादतेन रूपणस्य नास्ति। सर्ववस्तुषु निर्गुणः चित्कलाम् अर्थात् भगवतः परमात्मनः या मुख्या तेषां चित्शक्तिः वर्तते। चित्शक्तिरेव चित्कला, सा एव शक्तिः ईरूपा। ताम् इम समाश्रित्य आश्रयण विधाय सह ईश्वरः
पूर्ण अर्थात जगद रूपः भवति। तो अत्रापि प्रश्नः वद भवति, किम ईश्वरः जगत रचयति आहुषित स्वयं जगद रूपेण परिवर्तते? अत्र प्रश्नद्वयम्। प्रायः जनाः कथयन्ति परब्रह्म जगत् सृष्ट्वा जगतः तत्र सर्जनं विदधाति, तर्हि जगत् रूपः कथं स्यात्? तत्र एवमस्ति, अत्र प्रमाणं वर्तते। सदेकाग्रस आसीत् स अकामयत एकोऽहं बहुस्याम्। अनेन किं ज्ञायते? स परमात्मा एव आत्मनः जगत् रूपेण सर्जयति। यतोहि तत्र अत्र श्रुतिः प्रमाणं वर्तते। स स्वयमेव तत्र उपनिषदि उक्तं वर्तते, सदेकग्र आसीत् सः अकामयत एकोऽहं बहुस्याम्। तस्मात् वा एतस्माद् आकाशः सम्भूता, आकाशात् वायुः, वायुरग्निः, अग्निरापः, अद्या पृथ्वी, पृथिव्यो अन्नम्। एवं रूपेण तत्र सृष्टिप्रकारः कश्चन कथितः वर्तते। तत्र किमस्ति? स एव परमात्मा जगद रूपेण परिवर्तते। अतएव अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्ततेऽर्थभावेन प्रक्रिया जगतो यतः, अत्रापि अर्थभावेन स एव विवर्तते। अत्रापि तत्र पर शब्द ब्रह्म विषयेपि तथैव प्रतिपादितं। अर्थात परमात्मा आत्मानमेव जगद रूपेण परिवर्तयति। अतएव अखिलेपि जगति तद्रूपं वर्तते। जनाः अपि कथयन्ति कणे कणे भगवतः नारायणस्य वासः वर्तते। वसति अखिल संसारे असौ वासुः, वासुश्च देव इति वासुदेवः। अतएव वासुदेव एतस्य व्याख्यानं तत्र विष्णुपुराणे विहितं वर्तते, यत्र अनेकेषां नाम्नां तत्र व्युत्पत्तिः दर्शिता वर्तते तत्रैव। तो एवं अत्रापि तथा एकत्र असद्वा इदमग्रासीत् ततो वै सदजायत एवं रूपेण तथा वर्णनं वर्तते। तस्यापि किञ्चित् व्याख्यानं भिन्नं वर्तते। तो एवं परमेश्वरः निर्गुणः अरूपः ईं मायाम् आश्रित्य कथं भूतः स परमात्मा व्यापकः वर्तते। यदा व्यापकः भवति कदाचित् सगुणोपभवति। सः ण इत्यस्य ईश्वरः आसीत् एवं तत्र तात्पर्यम्। अत्र असत् वा इदमग्रासीत् ततो वै सदजायत इत्यस्य किं तात्पर्यम्? असत् नाम तत्र निर्गुणः, सः निर्गुणः वर्तते, स परमात्मा। इदं ब्रह्म पूर्वं निर्गुणत्वेन विद्यमानम् आसीत्, ततः वै सद अजायत। ततः सद्रूपः भवति, कदाचित् सगुणः अपि भवति। अतएव सद अजायते एव रूपेण। तसद्वै इति निश्चयेन तत्र अग्रे सृष्टेः पूर्वम् इदम् अकार रूपाक्षरात्मकम् आसीत्। ततो अक्षरात्
असतः वै सत् सगुणं स्वरूपं जातं यदा ईं चित्त शक्तिम आश्रित्य तिष्ठति तदा तस्य सत् रूपं भजते। एवं अयुनित्यस्य व्याख्यानं वर्तते। अकारः परब्रह्म स ईं चित्त शक्ति मायाम् आश्रित्य उ व्यापकः न ईश्वरः भवति। एवं रूपेण अयुनित सूत्रस्य व्याख्यानम्। अन्यत्रापि तथा प्रतिपादनं वर्तते। अक्षराणाम् अकारोऽस्मि इति गीतायामपि कथितं। येन अकारेण भगवतः श्रीमन्नारायणस्यैव ज्ञानं भवति। अन्यत्रापि तथैव प्रतिपादः। अकारः सर्ववर्णाग्रः प्रकाशः परमेश्वरः आद्यम् अन्त्येन संयोगात् अहम् इत्येव जायते। अहं ब्रह्म इत्यस्य तात्पर्यं किमस्ति? प्रायः एतस्य व्याख्यानं जनाः विद्वांसः इत्थमपि कुर्वन्ति। अहम् अर्थात् अहं जीवाख्यः ब्रह्म परब्रह्मस्वरूपं वर्तते। एवं रूपेण कश्चन व्याख्यानं विदधाति। अत्र शब्दब्रह्मणः स्वरूपं किं वर्तते? तत्र वर्णसमाम्नाये प्रथमः वर्णः भवति अकारः, अन्त्यः वर्णः भवति हकारः। अह अहम् इत्युक्ते शब्दब्रह्म इति भवति। अकारः सर्ववर्णाग्रः प्रकाशः परमेश्वरः। सर्वप्रकाशः परमेश्वरः सर्ववर्णाग्रः यः अकारः स साक्षात् परमेश्वरः ब्रह्मस्वरूपः। तत्र आद्यम अन्त्येन संयोगात्, तो आद्यम यः अकारः अन्त्येन हकारेण संयोगात् अहम् इत्येव रूपेण तस्य भगवतः श्रीमन्नारायणस्य स्वरूपं वर्तते। स एव परब्रह्मत्वेन स्वीक्रियते। तादृशः परमेश्वरः एतत्स्वरूपं शब्दब्रह्मात्मकः इत्यपि ज्ञायते। आदिरन्तेन सहेता इत्यनेन अकारः अन्त्यः हकारः अकारादिहकारान्तः वर्णाः परमात्मनः नामधेयः इत्येवं रूपेण नन्दिकेश्वरेण तत्र अहम् इत्यस्य व्याख्यानं विहितं। सर्वं परात्मकं पूर्वं ज्ञप्तिमात्रमिदं जगत् ज्ञप्तेर्बभूव पश्यन्ति मध्यमा वाक् ततः स्मृता वक्रे विशुद्धचक्राख्ये वैखरी सा मता ततः सृष्ट्याविर्भाव माद्यात्मो मध्यमा वाक् समायुतम्। प्रायः केचन व्याख्यां कुर्वन्ति यत् तत्र पराख्या या वाणी सा तत्र वैयाकरणनिकाये प्रसिद्धा नास्ति। पश्यन्ति मध्यमा वैखरी एताः एव तिस्रः वाण्यः सन्ति इति व्याख्यायन्। तेषां कृतेपि एतत् कथनं वर्तते। यद्यपि तत्र नागेशभट्टः पराख्यां वाणीं सम्यक्तया उपस्थापितवान् स्वकीये ग्रन्थे, तथापि केचन यतोहि भिन्ना भिन्ना मतिर्भवति इति कृत्वा एवं तत्र वाक्यपदीयकारोऽपि पराख्यां वाणीं स्वीकरोति तथा व्याख्यानं तत्र विहितं वर्तते। तदेव सर्वम् अत्र यत् वैयाकरणपरम्परा तस्यां परम्परां ये च सिद्धान्ताः राजन्ते तेषां तथैव विवेचनमत्रापि कृतं वर्तते। सर्वं परात्मकं पूर्वं, परं पूर्वं नाम सृष्ट्यादौ, सृष्टेः प्राक् सर्वं परात्मकं ज्ञप्तिमात्रम् इदं जगत्। इदं जगत् केवलं ज्ञप्तिमात्रं वर्तते। अर्थात् तत्र कुत्रापि तद् जगत् प्रसिद्धं नास्ति। एतस्य किं तात्पर्यं? यत् निर्गुणं परं ब्रह्म वर्तते, यत् येन ब्रह्मणा तत्र चित्शक्तिरपि नाश्रिता स्वातन्त्र्येण वर्तते सः, अतएव निर्गुणः वर्तते। यतोहि सगुणत्वम् ईं शक्तिं विना न भवितुमर्हति इति कृत्वा तस्य निर्गुणत्वं। यदा ताम् आश्रयति
तदा स सगुणः भवति, तदैव सृष्टिर्जायते। अतएव यः कश्चन सिद्धान्तः वर्तते तत्र सांख्यानां तत्रापि इत्थमेव प्रतिपादितं। यदा पुरुषः प्रकृतिम् आश्रयति तदा तत्र महत्तत्त्वं जायते, महत्तत्त्वात् अहं तत्त्वमेव रूपेण तत्र सृष्टिकारः कश्चन तत्र कथितः वर्तते। तथैव अत्रापि यदा परब्रह्म निर्गुणः पराख्यः सः ईं शक्तिम् आश्रयते, चित्शक्तिम् आश्रयते। अतएव सृष्टे पूर्वम् इदं जगत् केवलं ज्ञप्तिमात्रं बिन्दुरूपं वर्तते। तत्र परब्रह्मणि गर्भे एव तत्र स्थितं भवति इति कृत्वा ज्ञप्तिमात्रमिदं जगत्। ज्ञप्तेर्बभूव पश्यन्ति, तो तस्मात् बिन्दुमात्रात् तत्र पश्यन्ति भवति, पश्यन्ति वाणी भवति। ततः मध्यमा वाक् स्मृता, अनन्तरं तत्र मध्यमा वाक् भवति। कुत्र भवति मध्यमा वाक्? तो चक्रे विशुद्ध तत्र वक्त्रे विशुद्धचक्राख्ये, विशुद्धचक्राख्ये वक्त्रे वैसा वैखरी मता। तो विशुद्धचक्राख्ये वक्त्रे सा एव वाणी वैखरी रूपेण प्रवर्तते। तो सृष्ट्याविर्भावं भावं आद्यात्मं मध्यमा वाक् समायुक्तम्। तो सृष्ट्याविर्भावम् आद्यात्म मध्यमा वाक् समायुक्तम्। अत्र यः तत्र सृष्टि भवति कदा प्रकृति भवति? मध्यमा वाक् समायुतम् आद्यात्मं सृष्ट्याविर्भावम्। अर्थात यदा तत्र मध्यमा वाक् समायुतम्, मध्यमा वाक् यदा आय भवति तदैव सृष्टि संबंधी कार्यं वर्तते। यतो हि ईश्वरः एव अनादिजीवोपाश्रित कर्म प्रेरित प्राण व्यापारानन्तरं नाभौ पराख्यं माया परिणामम् उपेत्य हृदि पश्यन्त्याख्यम् उपेत्य विशुद्धचक्रे मध्यमाम् उपेत्य पश्चात् वक्त्रे वैखर्यात्मकं स्वरूपं वेदादिरूपो तद्भवति। अतएव तत्र पूर्वं वेदस्वरूपं तस्य जायते, श्रुतिरपि तथैविधभागे विश्वा भुवनानि यज्ञे रूपेण तत्र भवति। तो सूक्ष्मभागेव विश्वाकारेण परिणमते विवर्तते इत्यपि तत्र कथितं वर्तते। अन्यत्रापि वेदे कथितं वाचैव विश्वं बहुरूपं निविद्धं तदेकदेकं प्रविभज्योपभुङ्क्ते, एवं रूपेण तत्र प्रतिपादितमस्ति। एवमेव अत्र सर्ववस्तुषु परापश्यन्ति मध्यमा वैखरीषु तत्र इं चित्कलामाश्रित्य अत्र तादृशं स्वरूपं जायते, सृष्टेः आरम्भः भवति। अत्र एतादृशं स्वरूपं व्याख्यातमस्ति। अत्रापि भाष्यकारः तस्य विषये वक्ति अकारं सन्निधीकृत्य जगतां कारणात्वतः ईकारः सर्ववर्णानां शक्तित्वात् कारणं मतं जगत्सृष्टुमभूदिच्छा यदा ह्यासीत् तदा भवत् कामबीजमिति प्राहुर्मुनयो वेदपारगाः। अकारो ज्ञप्तिमात्रं स्यात् इकारश्चित्कलामता उकारो विष्णुरित्याहुर्व्यापकत्वान् महेश्वर। तो अकारं सन्निधीकृत्य जगतां कारणत्वतः अकारं सति। तो हि जगतां कारणं तत्र यद् भवति यः अकारः तम् अकारं सन्निधीकृत्य इकारः यः वर्तते सर्ववर्णानां शक्तित्वात् कारणं वर्तते। जगतः कारणम् अकारः, सर्ववर्णानां कारणम् इकारः, एव कारणशक्तिरूपेण वर्तते।
जगत् सृष्टु भवेदिच्छा। यदा तत्र अकारः हकारेण युक्तः भवति तदा जगत् सृष्टुं तत्र इच्छा भवति। तो जगत् सृष्टुम अभूदिच्छा यदा ह्यासीत् तदा भवति। यदा इच्छा संजाता तदा एतस्य जगतः सृष्टि संजाता। काम बीज मितिर्माहुः, अतएव ईम इति काम बीजमपि उच्यते। के कथयन्ति? वेदपारगाः मुनयः कथयन्ति। एवमेव अग्रेपि उच्यते अकारः ज्ञप्ति मात्रम्। अकारः ज्ञप्तिनां मात्रं न बिंदु मात्रम्। इकारः चित्कलामता, चित्कला तत्र ये तस्मिन् विषये पूर्वं चित् शक्तिः, कला नाम अत्र शक्तिः, चित्कला अर्थात् चित् शक्तिः वर्तते। उकारः विष्णुः इत्याहुः। विष्णोति व्याप्नोति जगत् इति विष्णुः। उकारः विष्णुः, सर्वजगद्व्यापकः यः विष्णुः नारायणः स एव उकारः। व्यापकत्वान् महेश्वरः, स एव व्यापकः सर्वत्र वर्तते, स एव विष्णुः महेश्वरोऽपि भवति। अतएव महेश्वरोऽपि सः वर्तते। उकारः उ उमेशः इत्यत्र उक्तं वर्तते। इ इन्द्रः उ उमेशः अत्र इ इत्यत्र यद्यपि तत्र भिन्नः अर्थः कश्चन वर्तते इन्द्रः इत्यत्र उ इत्यत्र, किन्तु अत्र स एव उकारः। तत्र उकारः सर्वव्यापकत्वात्, तत्र उकारः विष्णुः और व्यापकत्वात् स एव महेश्वरः भवति। एवमेव तत्र अन्यत्र प्रतिपादितं वर्तते स्वप्रकाश परमात्म वस्तुनः दृश्यमान जगतः सृक्षया कामतः परशिव प्रवेशनम काम बीजमिदमेव निश्चितम्। तो स्वप्रकाश परमात्म वस्तुनः दृश्यमान जगतः सृक्षया, यद्यपि तज्जगत् भगवतः श्रीमन्नारायणस्य गर्भे तिष्ठति। यतो यदा महाप्रलयः जायते सम्पूर्णः अपि सृष्टिलयमेति, तदन तस्मिन् समये सम्पूर्णमपि ब्रह्माण्डं भगवतः श्रीमन्नारायणस्य निर्गुणभूतस्य, अतएव असद्रूपत्वं तस्य भवति इति कृत्वा तस्य गर्भे सर्वं भवति, बीजरूपेण तिष्ठति। अतएव अत्र स्वप्रकाश परमात्म वस्तुनः, यद्यपि तज्जगत् तस्य भगवतः नारायणस्य गर्भे तिष्ठति, किन्तु तज्जगत् तत्र अदृश्यं वर्तते। अतएव दृश्यमान जगतः सृक्षया, दृश्यमानं यज्जगत् तस्य सृक्षया सृष्टुमिच्छया परशिव कामतः परशिव प्रवेशनम। कामतः, कामतः नाम चित् कला आश्रित्य तेन प्रेरितः, तया प्रेरितः परशिव प्रवेशनम काम बीजम इदमे। अतएव तत्र इदं काम बीजम ईम रूपम या कला शक्ति तत्र वर्तते। तो परशिव प्रवेशनम काम बीजम येन तत्र सर्वत्र प्रवेशं विधाय सृष्टि रूपं स्यात् इति कृत्वा काम बीजं वर्तते। काम इच्छा तद् बीजं, काम एव तत्र इच्छा रूपं यद् बीजं। यतो हि यावद् इच्छा न भवति तावत् कर्मणि प्रवृत्तिर्न भवति इति कृत्वा तां चित्कलाम् आश्रित्य भगवान् श्रीमन्नारायणः एमां सर्वां सृष्टिं करोति इत्यर्थः, जगतः सृष्टिं करोति। अतएव अत्र बीजं बिन्दुद्वयारूढं सार्धयोनिस्वरूपकं महाकामकलारूपमात्मानं चिन्तयेत् प्रिये इति भगवान् शिवः तत्र भगवतीं शिवां बोधयन् कथयति। तो बिन्दुद्वयारूढं बीजं सार्धयोनिस्वरूपकं महाकामकलारूपम् आत्मानं चिन्तयेत्। तो सार्धयोनिस्वरूपकं बिन्दुद्वयारूढं महाकामकलारूपं बीजम् आत्मानं चिन्तयेत् एवं रूपेण तत्र उपदिशति। अनेन ज्ञायते किं
यत् सम्पूर्णः यः संसारः वर्तते सः भगवता श्रीमन्नारायणेन सृष्टः स्वेच्छया। सृष्टा नाम स एव श्रीमन्नारायणः जगद्रूपेण आत्मानं तत्र प्रकाशयति। एवं रूपेण तत्र स्वरूपं वर्तते। अत्र उणीश्वरः इति लिखितं वर्तते। जगद्रूपः उणीश्वरः। उणीश्वरः इत्यस्य किं तात्पर्यम्? व्यापकत्वेन ईश्वरः आसीत् इति उणीश्वरः इत्यस्य तात्पर्यं वर्तते। अग्रे सूत्रमस्ति ऋलृक् इति। ऋलृक् इति सूत्रस्य व्याख्यानं नंदिकेश्वरः विदधाति। ऋलृक् सर्वेश्वरो मायां मनोवृत्तिमदर्शयन् तामेव वृत्तिमाश्रित जगद्रूपम् अजीजनत्। तो ऋलृक् इत्यस्य स्वरूपं वदति। ऋकारः परमेश्वरः। कथं भूतः परमेश्वरः? ऋकारात्मकः। सः ल्रीं मायाख्यां मनोवृत्तिम् आश्रितो। ऋलृक् अत्र सर्वेश्वरः। ऋ इति सर्वेश्वरः, लृ इति माया। कथं भूता माया? मनोवृत्ति रूपा। तो सर्वेश्वरः मायां मनोवृत्तिम् अदर्शयत्। अर्थात तत्र पूर्वं मायां तत्र प्रदर्शयत् प्रादर्शयत्, अनन्तरं तामेव वृत्त्यात्मकां मायाम् आश्रित्य एतत् यत् जगत् वर्तते तत् जगत् रूपम्। अर्थात तत्र दृश्यमानं जगत्, दृश्यमान जगतः। अतः पूर्वं यथा उक्तम् आसीत् दृश्यमान जगतस्य शिक्षया। तो जगत् रूपम् अजीजनत्। जगत् रूपम् अजीजनत् अर्थात दृश्यमानं यत् जगत् तत् अजीजनत् उत्पादयामास इत्यर्थः। एवं अतएव तत्र ऋकारः इत्यस्य तत्र परमेश्वर इति अर्थः कथं भवितुमर्हति इत्यत्र किं प्रमाणम्? तो ऋतं सत्यं परब्रह्म पुरुषं कृष्णपिङ्गलम् इति श्रुतिः अत्र प्रमाणं वर्तते। सः परमेश्वरः ऋत्यात्मकः सत्यात्मकः परात्मकः ब्रह्म वर्तते, पुरुषसंज्ञकः कृष्णपिङ्गलम्। तत्र स्वयं परमेश्वरः कथं सृष्टिरूपेण आत्मानं परिणयति इत्यत्रापि किञ्चित् प्रमाणं वर्तते। अत्रापि श्रुतिरेव प्रमाणं। यथा पूर्वमस्माभिः उक्तमासीत् सः अकामयत बहुस्यां प्रजायेयत एवं रूपेण बहुस्याम् इति तत्र उक्तिर्वर्तते। बहुस्यां प्रजायेयो एवं रूपेण वर्तते। तो एवं एतेषां स्वरूपं मनोवृत्तिविषयेपि तत्र प्रमाण। ऋकारां मनोवृत्तिम् इत्यस्य अपि तत्र प्रमाणः। मम चाभून् मनोरूपं ऋकारः परमेश्वरी। परमात्मा कथयति मनोरूपं ऋकारः मम चाभून्। अनेन ऋकारः तत्र मनोवृत्ति भगवतः कथ्यते इत्यतः। ऋकारः परमेश्वरः ऋकारां मनोवृत्तिम् आश्रित्य तत्र इमं जगत् रूपम् उत्पादयति इत्यर्थः ऋलृक् इत्यस्य तात्पर्यं वर्तते। यतोहि मनोवृत्तिरेव सा माया भगवतः वर्तते। सा चित्शक्त्येन चित्शक्त्या कलाशक्त्या इत्यनेन ऋकारेण च सा एव शक्ति भगवता श्रीमन्नारायणस्य उच्यते। अन्यत्रापि तथा तत्र प्रतिपादितं वर्तते। स्वेच्छया स्वस्य चिच्छक्तौ विश्वम् उन्मीलयत्यसौ
वर्णानां मध्यमं क्लीवं रिलिवर्णद्वयं विदुः इत्यपि तत्र विचारः वर्तते। अग्रे तत्र सूत्रं वर्तते ए ओं इति सूत्रमस्ति। ए ओं इत्यस्य किं तात्पर्यम्? ए ओं मायेश्वरात्मैक्य विज्ञानं सर्ववस्तुषु साक्षित्वात् सर्वभूतानां स एक इति निश्चितम्। तात्पर्यं किम्? यदा सृष्टिकामनया सः निर्गुणः परमात्मा इं चित् शक्तिम् आश्रित्य तिष्ठति, व्यापकत्वेन तिष्ठति, तदा सा ए ओ इति रूपं धारयति। अतएव ए ओं इति स्वरूपं कीदृशं वर्तते? मायेश्वरयोः ऐकात्म्यं जायते। तो यदा ऐक्यात्मकं जायते तदेव तस्य तत्र मायेश्वरात्मैक विज्ञानं सर्ववस्तुषु प्रतीयते। सः कथं भूतः भवति? सर्वभूतानां साक्षित्वात् स एक इति निश्चितम्। तो सर्वभूतानां साक्षी भवति। तो सर्वभूतानां साक्षित्वात् सः एकः प्रतीयते। ए इति रूपेण ओ रूपेण इति प्रतीयते। अत्रापि कश्चन विचारः करणीयः भवति। यतोहि अत्र जन्यजनकत्वं च स्वस्य तद्रूपेण वर्तमानत्वात् तद्रूपेण तस्य प्रतीतिः भवति। यद्यपि केचन कथयन्ति यदा तत्र ईभावः ऊभावः अभावः ईभावः अभावः ऊभावः इति रूपं वर्तते, तत्र दैत्यं स्यात् अद्वैतस्य हानिः स्यात् इति वक्तुं शक्यते। तत्र श्रुत्या सा शंका निवार्यते। तत्सृष्ट्वा तदेवानुप्राविशत् तदनुप्रविष्टम् एवं रूपेण श्रुतिः भवति। तया श्रुत्या ज्ञायते यत् स परमेश्वरः यः वर्तते सः एकः एव, तस्मात् भिन्नं किमपि नास्ति। यत् जगत् वर्तते तदपि तद्ब्रह्मस्वरूपमेव, ततो व्यतिरिक्तं किमपि नास्ति इति कृत्वा अद्वैतसिद्धिर्जायते। अत्र आकार उकाराभ्यां निष्पन्न प्रणरूपेण ओकारेण सगुण निर्गणोः ऐक्यं बोधितम्। तो अनेनैव दृष्टान्तेन सर्वत्रैक्य बुद्धौ तत्र द्वैतस्य प्रतीतिर्न भवति, द्वैतनाशो जायते। अपि च समष्टिव्यष्टिभेदेन पूर्ववर्णयुत द्वितीयस्य तद्युक्त तृतीयस्य च समन्वय बोधकम् इदं सूत्रं वर्तते। यतोहि अत्र अ अक्षरात्मकः ई मायायुक्तः सन् यः स एव परमात्मा उ ज्ञानरूपः प्रज्ञानात्मा सर्ववस्तूनाम् एकत्वं तत्र द्योतयति। एवं रूपेण तत्र अद्वैतोत्पत्तिः सम्भवति। तस्य नानत्वं जनजनकत्वं च न भवति अनेन रूपेण। अर्थात् तत्र स्वयमेव, यतोहि स्वयमेव तत्र बहुत्वेन आत्मानं कर्तुम् इच्छति, अतएव तस्मिन् जगति तत्र प्रविशति एव। तत्रैव तत्सृष्ट्वा तदेवानुप्राविशित्यस्य किं स्वरूपम्? यतोहि आत्मानं तद्रूपेण स्वयमेव तत्र प्रवर्तयति, अवेत एव तत्र तादृशं स्वकीयमेव स्वरूपं तिष्ठति, भिन्नं स्वरूपं न भवति तस्य। एवं तत्र अन्यत्रापि तथा प्रतिपादितं। शृणुत्वं सावधाने चतुर्णामपि साम्यता वेदानां च महाभाग चतुष्काणां योच्यते। ब्रह्मशब्देन यद्वस्तु तत्प्रज्ञानमुदीरितं प्रज्ञानं ब्रह्म यस्मादि तस्मात् ब्रह्मास्म्यहं ततः तद्ब्रह्म सर्वसाक्षित्वात् तत्त्वमस्येव तत्त्वतः अन्यत्ववारणार्थाय यद्वयमात्मेत्यथर्वणि। अर्थात अत्रापि अत्र सनक दक्षामूर्ति संवाद विषये महावाक्ये तत्र विवरणं वर्तते। अहं ब्रह्मास्मि इत्यस्मिन् विषये
कथम तथा भूतं सर्वतं सृजति वेदानां च महाभाग चतुष्काणाम् इह उच्यते चतुर्णामपि वेदानां तत्र यस्वरूपं वर्तते तत् किम् अस्ति ब्रह्म शब्देन यद्वस्तु यत् प्रज्ञानम् उदीरितं तो ब्रह्म शब्देन यद्वस्तु प्रज्ञान रूपेण यत् उच्यते तत् प्रज्ञानं ब्रह्म न तत्र ज्ञानं यत् ब्रह्म ब्रह्मणा यत् स्वरूपस्य ज्ञानं तद् ब्रह्म ज्ञानं प्रज्ञानमेव तद् ब्रह्म भवति तस्मात् ब्रह्मास्मि अह इति तो तस्मात् ब्रह्मास्म्य अह इत्यस्य किं तात्पर्यम् अर्थात अवर्णात् ह पर्यन्तं यः वर्णसमुदायः तद्रूपः अहम् अर्थात शब्द ब्रह्मात्मकः अहं वर्ते इति अहम् इति रूपं तत्र अहं ब्रह्मास्मि एतस्य किं तात्पर्यम् अर्थात यत् अस्माकं परमात्मस्वरूपं वर्तते ब्रह्मरूपं तद् अह इति रूपेण वर्तते इत्यस्य तात्पर्यम् अह इति अर्थात तत्र शब्द ब्रह्मात्मकस्वरूपं वर्तते अतएव तद्ब्रह्म सर्वसाक्षित्वात् तत्त्वमस्येव तत्त्वतः तो सर्वसाक्षित्वात् तद्ब्रह्म शब्दात्मकं यद् ब्रह्म तत्त्वमसि एव तत्त्वतः तदपि वर्तते एवं रूपेण तथा तत्र व्याख्यातमस्ति एवं अग्रेपि एतस्य व्याख्यानम् अयौच इति विषये वर्तते तत्रापि वयम् एतस्य समाधानम् अग्रे करिष्यामः यतोहि समयः सञ्जातः अतः एतावत्पर्यन्तमेव अद्य एतद् व्याख्यानं भवति अग्रे अयौच इति सूत्रात् तत्र हैवर्ट् सूत्रपर्यन्तं यत् व्याख्यानं तस्मिन् विषये वयं श्वः तत्र चिन्तनं कर्ता स्मः अधुना अद्य अत्र विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।